तृतीयः सर्गः पुत्रानुशासनं तेषामञ्जलिपद्मानि प्रगृहीतानि सर्वशः प्रतिगृह्याब्रवीद्राजा तेभ्यः प्रियहितं वचः अहोऽस्मि परमप्रीतः प्रभावश्चातुलो मम यन्मे ज्येष्ठं प्रियं पुत्रं यौवराज्यस्थमिच्छथ इति प्रत्यर्चतान् राजा ब्राह्मणानिदमब्रवीत् वसिष्ठं वामदेवं च तेषामेवोपशृण्वतां चैत्रश्रीमानयं मासः पुण्यः पुष्पितकाननः यौवराज्याय रामस्य सर्वमेवोपकल्पताम् राज्ञस्तु परते वाक्ये जनघोषो महानभूत् शनैस्तस्मिन् प्रशान्ते च जनघोषे नराधिपः वसिष्ठं मुनिशार्दूलं राजा वचनमब्रवीत् अभिषेकाय रामस्य यत्कर्म सपरिच्छदम् तदद्य भगवान् सर्वमाज्ञापयितुमर्हति तच्छ्रुत्वा भूमिपालस्य वसिष्ठो द्विजसत्तमः आदिदेशाग्रतो राज्ञस्थितान् युक्तान् कृताञ्जलीन् सुवर्णादीनि रत्नानि बलीन् सर्वौषधीरपि शुक्लमाल्यानि लाजांश्च पृथक् च मधुसर्पिषे आहतानि च वासांसि रथं सर्वायुधान्यपि चतुरङ्गबलं चैव गजं च शुभलक्षणं चामरव्यजने श्वेते ध्वजं छत्रं च पाण्डरं शतं च शातकुम्भानां कुम्भानामग्निवर्चसां हिरण्यशृङ्गमृषभं समग्रं व्याघ्रचर्म च उपस्थापयेत प्रातरग्न्यगारं महीपतेः यच्छान्यत् किञ्चिदेष्टव्यं तत् सर्वमुपकल्प्यताम् अन्तःपुरस्य द्वाराणि सर्वस्य नगरस्य च चन्दनस्त्रग्भिरच्यन्तां धूपैश्च घ्राणहारिभिः प्रशस्तमन्नं गुणवद्धति क्षीरोपसेचनं द्विजानां शतसाहस्रं यत् प्रकाममलं भवेत् सत्कृत्य द्विजमुख्यानां श्वः प्रभाते प्रदीयतां घृणन्धति च लाजाश्च दक्षिणाश्चापि पुष्कलाः सूर्योऽभ्युदितमात्रेष्व भविता स्वस्तिवाचनं ब्राह्मणाश्च निमन्त्र्यन्तां कल्प्यन्तामासनानि च आबध्यन्तां पताकाश्च राजमार्गश्च सिच्यतां सर्वे च तालावचरा गणिकाश्च स्वलङ्कृताः कक्ष्यान् द्वितीयामाश्रित्य तिष्ठन्तु नृपवेश्मनः देवायतनचैत्येषु सान्नभक्ष्याः सदक्षिणाः उपस्थापयितव्याः स्युः माल्ययोग्याः पृथक् पृथक् दीर्घासि बद्धा योधाश्च सन्नद्धाः हृष्टमानसाः महाराजाङ्गणं सर्वे प्रविशन्तु महोदयम् एवं व्यादिश्य विप्रोतौ क्रियास्तत्र सुनिष्ठितौ चक्रतुश्चैव यच्छेषं पार्थिवाय निवेद्य च क्रतुमित्येव चाब्रूतामभिगम्य जगत्पतिं यथोक्तवचनं प्रीतौ हर्षयुक्तौ द्विजर्षभौ ततः सुमन्त्रं द्युतिमान् राजा वचनमब्रवीत् रामः कृतात्मा भवता शीघ्रमानीयतामिति स तथेति प्रतिज्ञाय सुमन्त्रो राजशासनात् रामं तत्रानयाञ्चक्रे रथेन रथिनां वरम् अथ तत्र समासीनास्तदा दशरथं नृपम् उपविष्टाश्च सचिवा राजानश्च सनैगमाः प्राच्योदीत्याः प्रतीच्याश्च दक्षिणात्याश्च भूमिपाः म्लेच्छाश्चार्याश्च ये चान्ये वनशैलान्तवासिनः उपासाञ्चक्रिरे सर्वे तन्देवा इव वासवम् तेषां मध्ये स राजर्षिः मरुतामिव वासवः प्रासादस्थो रथगतं ददर्शायान्तमात्मजं गन्धर्वराजप्रतिमं लोके विख्यातपौरुषं दीर्घबाहुं महासत्त्वं मत्तमातङ्गगामिनं चन्द्रकान्ताननं राममतीव प्रियदर्शनं रूप औदार्यगुणैः पुंसां दृष्टचित्तापहारिणं धर्मावितप्ताः पर्जन्यं ह्लादयन्तमिव प्रजाः न ततर्पसमायान्तं पश्यमानो नराधिपः अवतार्य सुमन्त्रस्तं राघवं स्यन्दनोत्तमात् पितुः समीपं गच्छन्तं प्राञ्जलिः पृष्ठतोऽन्वगात् सतं कैलासशृङ्गाभं प्रासादन्नरपुङ्गवः आरुरोह नृपं द्रष्टुं साहसूतेन राघवः सप्राञ्जलिरभिप्रेत्य प्रणतः पितुरन्तिके नाम स्वं श्रावयन् रामो ववन्दे चरणौ पितुः तन्दृष्ट्वा प्रणतं पार्श्वे कृताञ्जलिपुटं नृपः गृह्याञ्जलौ समाकृष्य सस्वजे प्रियमात्मजं तस्मै चाभ्युदितं सौम्यं मणिकाञ्चनभूषितं दिदेशराजा रुचिरं रामाय वरमासनं तदासनवरं प्राप्य व्यदीपयत राघवः स्वयेव प्रभया मेरुमुदये विमलो रविः
तेन विभ्राजता तत्र सा सभाभिव्यरोचत विमलग्रहनक्षत्रा शारदी द्यौरिवेन्दुना तं पश्यमानो नृपतिस्तुतोषप्रियमात्मजम् अलङ्कृतमिमात्मानमादर्शतलसंस्थितं सतं सस्मितमाभाष्य पुत्रं पुत्रवतां वरः उवाचेदं मचो राजा देवेन्द्रमिव काश्यपः ज्येष्ठयामसि मे पत्न्यां सदृशां सदृशः सुतः उत्पन्नस्त्वं गुणश्रेष्ठो मम रामात्मजः प्रियः यतस्त्वया प्रजाश्चेमा स्वगुणैरनुरञ्जिताः तस्मात् त्वं पुष्ययोगेन यौवराज्यमवाप्नुहि कामतस्थं प्रकृत्यैव विनीतो गुणवानसि गुणवत्यपि तु स्नेहात् पुत्रवक्ष्यामि ते हितं भूयो विनयमास्थाय भव नित्यं जितेन्द्रियः कामक्रोधसमुत्थानि त्यजेथा व्यसनानि च परोक्षया वर्तमानो वृत्त्या प्रत्यक्षया तथा अमात्यप्रभृतिः सर्वाः प्रकृतिश्चानुरञ्जया कोष्ठागारायुधागारैः कृत्वा सन्निचयान् बहून् तुष्टानुरक्तप्रकृतिर्यः पालयति मेदिनीं तस्य नन्दति मित्राणि लब्ध्वा मृतिमिवापराः तस्मात् पुत्रत्वमात्मानं नियम्यैव समाचर तच्छ्रुत्वा सुहृदस्तस्य रामस्य प्रियकारिणः त्वरिता शीघ्रमभ्येत्य कौसल्यायै न्यवेदयन् सा हिरण्यञ्च गाश्चैव रत्नानि विविधानि च व्याधिदेशप्रियाख्येभ्यः कौसल्या प्रमदोत्तमा अथाभिवाद्य राजानं रथमारुह्य राघवः ययौ स्वं द्युतिमद्वेष्म जनौघैः परिपूजितः ते चापि पौरा नृपतेर्वचस्तच्छ्रुत्वा तदा लाभमिवेट्टमाशु नरेन्द्रमामन्त्रिगृहाणि गत्वा देवान् समानर्चुरतिप्रहृष्टाः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रकायां संहितायाम् अयोध्याकाण्डे पुत्रानुशासनं नाम तृतीयः सर्गः।